इयं आकाशवाणी संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी। आदौ मुख्य वार्ताः। भारतीय जनता पार्टीति दलस्य वरिष्ठ नेता सांसदः च ओम बिरलाः अद्य अनवरतं द्वितीय वारं लोकसभायाः अध्यक्षः चितः। प्रधानमंत्री नरेन्द्र मोदी, विपक्षदलीय नेता राहुल गांधी, अन्येषां दलानां च नेतारः नवीन अध्यक्षाय शुभकामनाः अयच्छन्। भारतेन सबलं प्रतिपादितं यत् स्थायी अस्थायी श्रेण्ययोः विस्तारं कृत्वा संयुक्त राष्ट्र सुरक्षा परिषदि संशोधनस्य समयः आगतः। केन्यायां नवकर प्रस्तावम् अभिलक्ष्य प्रदर्शनकारिभिः संसद भवने आक्रमणं विधाय तदीय एकः भागः अग्निसात् कृतः। अनन्तरं आरक्षिणां कार्याचरणे पञ्च प्रदर्शनकारिणः मृताः। अद्य मादक पदार्थानां दुरुपयोगं अवैध तस्करणं च विरुध्य अन्ताराष्ट्रिय दिवसः विद्यते। अपि च तरणस्पर्धायां धनिधि देसिंघुः, श्रीहरि नटराजः च वैश्विक मानांकनस्य माध्यमेन पेरिस ओलंपिक स्पर्धायै स्थानं प्राप्तवन्तौ। इदानीं वार्ताः विस्तरेण। भारतीय जनता पार्टीति दलस्य वरिष्ठ नेता सांसदः च ओम बिरलाः अद्य अनवरतं द्वितीयवारं अष्टादश्याः लोकसभायाः अध्यक्षः चितः। असौ ध्वनिमतेन अध्यक्षपदाय चितः जातः। विपक्षदलेन अस्मै पदाय कांग्रेसदलीयः सांसदः के सुरेशः स्वीय प्रत्याशी उद्घोषितः, परञ्च तस्य कृते अनेन दलेन सदने मतदानाय बलं न प्रदत्तम्। अध्यक्षपदस्य निर्वाचनानन्तरं प्रधानमन्त्री नरेन्द्रमोदी, विपक्षस्य च नेता राहुलगांधी अथ च संसदीय कार्यमन्त्री किरण रिजिजुः श्रीबिरलाः अध्यक्षस्य आसनं समीपं नीतवन्तः। इतः पूर्वं यदा अद्य प्रातः सदनस्य उपवेशनं समारब्धं तदा प्रधानमन्त्री अपि च राष्ट्रिय जनतांत्रिक संयुतेः द्वादश च नेतारः श्रीबिरला इत्यस्मै अध्यक्षपदनिर्वाचनस्य प्रस्तावं प्रख्यापितवन्तः। विपक्षतः शिवसेनादलनेता अरविन्द सावन्तः, राष्ट्रवादी कांग्रेस पार्टीति दलस्य सुप्रिया सुले, समाजवादी पार्टीति दलस्य आनन्द भदौरिया च श्री सुरेशस्य पक्षे प्रस्तावं प्रस्तावितवन्तः। निजोद्बोधने श्री ओम बिरलाः सदनस्य सर्वेभ्यः सांसदेभ्यः धन्यवादम् अपि प्रदत्तवान्। निर्वाचितः अध्यक्षः श्री बिरलाः अभिव्यक्तवान् यत् सदनगत मूल्यानां लोकतांत्रिक परम्पराणां च समृद्धिः तस्य प्राथमिकता भविष्यति। असौ अग्रे अवोचत् यत् अष्टादश लोकसभा अखिले हि विश्वे लोकतन्त्रस्य महती उत्सवानुकूला वर्तते, यतोहि चतुष्षष्टिकोट्यधिकाः मतदातारः सोत्साहं निर्वाचने भागं स्वीकृतवन्तः। अपि च विगतेषु दशवर्षेषु जनानाम् आकांक्षाः, आशाः, अपेक्षाश्च संवर्धिताः। एतत् सर्वं सांसदानां कर्तव्यमस्ति यत् तैः जनानाम् आकांक्षाः प्रभाविरीत्या सम्पूरणीयाः। अध्यक्षेण सबलं प्रतिपादितवान् यत् सदने गतिरोधम् अतिरिच्य पारस्परिकी चर्चा विवादश्च करणीयः, अथ च विरोधस्य माध्यमः सदनस्य गरिमणः अनुरूपो भवेदिति। असौ पुनः समुदीरितवान् यत् सदनस्य गरिमानं सीमानं च अनुकूलं स्थापयित्वा एव सभापतिः कठोराचरणं समाचरति। ततः पूर्वं प्रधानमन्त्री नरेन्द्रमोदी अध्यक्षपदाय निर्वाचिताय श्रीबिरला इत्यस्मै शुभकामनाः अयच्छत्। उक्तवान् च यत् श्रीबिरला इत्यस्य द्वितीयवारं पुनः निर्वाचिते सति प्रसन्नम् अनुभवामि। विपक्षस्य नेता राहुलगांधी अपि तस्मै वर्धापनानि प्रदत्तवान्, प्रोदीरितवान् यत् सदनमिदं जनानां ध्वनेः प्रतिनिधित्वं करोति। असौ श्रीबिरला इत्यस्मै सदनस्य उचितसञ्चालने विपक्षस्य सहयोगस्य आश्वासनमपि प्रदत्तवान्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। भारतेन सबलं प्रतिपादितं यत् स्थायी अस्थायी श्रेण्ययोः विस्तारं कृत्वा सुरक्षा परिषदि संशोधनस्य समयः आगतः, येन हि संस्थेयं वैश्विक संघर्षैः प्रभावी विधिना निवारयितुं सक्षमा भवेदिति। सुरक्षा परिषदः वार्षिक प्रतिवेदने संयुक्त राष्ट्र महासभायां चर्चावधौ भारतस्य प्रतिनिधिः प्रतीक माथुरः प्रोदीरितवान् यत् सुरक्षा परिषदि साम्प्रतमपि विश्वासस्य संवर्धनं अथ च प्रदर्शने संशोधनस्य आवश्यकता दरीदृश्यते। केन्यायां प्रदर्शनकारिभिः संसद भवने आक्रमणं विधाय तदीय एकः भागः अग्निसात् कृतः। अनन्तरं आरक्षिणां कार्याचरणे पञ्च प्रदर्शनकारिणः मृताः। संसद्द्वारा एकस्य वित्त विधेयकस्य अभ्युपगमनानन्तरं आदेशे विधेयकं विरुध्य प्रदर्शनानि भवन्ति। अस्य विधेयकस्य द्वारा प्रशासनेन नैकेषु करेषु वृद्धिः कृता। जगतः नैकैः देशैः केन्यायां हिंसाचरणम् आलक्ष्य चिन्ता प्रकटिता। जनेभ्यः शान्तिस्थापनाय अभ्यर्थना अपि विहिता। अद्य मादकपदार्थानां दुरुपयोगम् अवैधतस्करणं च विरुध्य अन्ताराष्ट्रियदिवसः विद्यते। अयं दिवसः विश्व औषध दिवसरूपेण अपि सामान्यते। साक्षेन स्पष्टम् अस्ति यत् स्थगने निवेशः आवश्यकः अस्य वर्षस्य विषयः वर्तते। संयुक्त राष्ट्र महासभया गतशताब्दस्य 70 तमे वर्षे दिसंबर मासस्य 7 दिने स्वीकृते प्रस्तावे मादक पदार्थानां दुरुपयोगम् अवैध तस्करणं च विरुध्य दृढ संकल्पः कृतः। तदनु प्रतिवर्षं जून मासस्य 26 दिने अन्ताराष्ट्रिय दिवस रूपेण एतत् आमान्यते। आम आदमी पार्टीति दलस्य संयोजकाय अरविन्द केजरीवालाय सर्वोच्च न्यायालयेन दिल्ली उच्च न्यायालयस्य निर्णयं समाह्वानयुतायाः स्वीय याचिकायाः प्रत्यावर्तनाय अनुमतिः प्रदत्ता। कथिते मद्यनीति सम्बन्ध सदन धनशोधन प्रकरणे केजरीवालस्य मुक्तियाचिकायाः निम्न न्यायालयस्य निर्णये ह्यः दिल्ली उच्च न्यायालयेन अल्पावधिक निरोधनं कृतम्। तरणस्पर्धायां धनिधि दे सिंहुः श्रीहरि नटराजः च वैश्विक मानाङ्कनस्य माध्यमेन पेरिस ओलंपिक स्पर्धायै स्थानं प्राप्तवन्तौ। अस्मिन् सन्दर्भे भारतीय तरणस्पर्धा महासंघेन घोषणा कृता। फरवरी मासे फिलीपींस देशे आयोजितायां प्रतिस्पर्धायां 14-वर्षीया धनिधिः महिलानां शतमीटर स्पर्धायां चतुर्थं स्थानं प्राप्तवती। तत्रैव 200-मीटर प्रतिस्पर्धायां राष्ट्रिय मानाङ्कन धारकः नटराजः पुरुषाणां शतमीटर बैक स्ट्रोक इति स्पर्धायां स्वर्णपदकं प्राप्तवान्। पुरुषाणां आईसीसी 20-प्रति-20 क्रिकेट विश्व चषक स्पर्धा मालिकायां श्वः प्रथमे उपांत्य चक्रे अफगानिस्तान दलं दक्षिणाफ्रिका दलं विरुध्य क्रीडिष्यति। अनन्तरं द्वितीये उपांत्य चक्रे श्वः सायं भारत इंग्लैंड दलयोर मध्ये स्पर्धा गुवाना नगरे भविष्यति। ततः परं निर्णायक स्पर्धा शनिवासरे भविष्यति। अन्ते च मुख्य वार्ताः पुनरेकवारम्। भारतीय जनता पार्टीति दलस्य वरिष्ठ नेता सांसदः च ओम बिरलाः अद्य अनवरतं द्वितीयवारं लोकसभायाः अध्यक्षः चितः। भारतेन सबलं प्रतिपादितं यत् स्थायी अस्थायी श्रेण्ययोः विस्तारं कृत्वा संयुक्त राष्ट्र सुरक्षा परिषदि संशोधनस्य समयः आगतः। अद्य मादक पदार्थानां दुरुपयोगम् अवैध तस्करणं च विरुध्य अन्ताराष्ट्रिय दिवसः विद्यते इति वार्ताः।